नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मकाण्डमिति तृतीय अध्यायात् समुद्धृतः 20तमः श्लोकः अहमत्र पठामि। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। अथ श्लोकस्य पदच्छेदः। कर्मण एव हि संसिद्धिम् आस्थिताः जनकादयः लोकसङ्ग्रहम् एव अपि सम्पश्यन् कर्तुम् अर्हसि। अथ श्लोकस्य अन्वयः। जनकादयः कर्मण एव संसिद्धिम् आस्थिताः लोकसङ्ग्रहं सम्पश्यन् एव अपि कर्तुम् अर्हसि। अनन्तरं श्लोकस्य सारांशश्च। जनकादिराजर्षयः कर्मयोगादि एव परमं मोक्षं प्रापुः। अतः एव विश्वक्षेमम् उद्दिश्य एव त्वं तव कर्म आचर। धन्यवादः।